गुंजन नमस्कार। महदर। दीजिए प्रस्तुत है नाटक अंधेर नगरी ऑनलाइन संस्कृत में। ये मूल रचना है भारतेंदु हरिश्चंद्र की, जिन्होंने इसे आज से 140 साल पहले 1881 में लिखा था। इसका आधुनिकीकरण किया है श्री हिमाद्रि जोशी ने और संस्कृत अनुवाद किया है श्री चेतन गोयल ने। तो प्रस्तुत है अंधेर नगरी ऑनलाइन संस्कृत में। जयतु दिनस्य आरंभं जातं तथा च प्रतिदिवसानुसरेण अहं संकल्पं करोमि यत् मुकेश अंबानी महोदयेन दत्तं संपूर्णं डाटा अहं समाप्तं करोमि चेत् सर्वप्रथमम् अहं नारायण्या सह मम शिष्या सह अंतर्जाल माध्यमेन वार्तालापं करोमि। नारायणी ट्रेन ट्रेन। गुरुमा प्रणाम गुरुमा। हरिओम हरिओम। किं प्राप्तवती? गुरुमा अहम एकस्या अति सुंदर नगर्याः पुरतः अस्मि। मार्गे किमपि खादितवती? आम गुरुमा, मार्गे आरक्षकस्य दण्डान् खादितवती। अरे, आरक्षकः बालिकां ताडितवान्? न गुरुमा, वस्तुतः सा आरक्षिका आसीत्, न तु आरक्षकः। स्मरणं कार्यतु। बालिके ध्यानं ददातु, ध्यानं ददातु। लॉकडाउन मध्ये यदि बहिर्गमिष्यति चेत् दण्डान् एव खादिष्यति। गुरुमा, किन्तु एतत् आदेशं तु भवती एव ददाति। तर्हि एतस्मात् कथायाः एषा शिक्षा मिलति यत् यदि भवत्याः पिता अपि बहिर्गमनस्य आदेशं ददातु चेत् न गन्तव्यम्, अन्तः एव भव। इदानीं नगर्याः विषये अपि श्रावयतु। गुरुमा, कि वदानि गुरुमा? भारतम् इव अत्रापि सर्वत्र लॉकडाउन इव वर्तते, किन्तु गृहं, विद्यालयम्, आपणं सर्वम् अन्तर्जालमाध्यमेन एव चलन्ति। इदानीं तु भिक्षामपि अन्तर्जालमाध्यमेन एव मिलति। भिक्षाम् अपि अन्तर्जालमाध्यमेन मिलति। अरे, गोवर्धनी न दृश्यते। गोवर्धनी, क्षम्यताम्, किंचित कार्ये व्यस्ता आसम्। आम्, भवतः दूरवाणीतः आगता ध्वनिं श्रुत्वा सर्वे ज्ञातवन्तः यत् भवती बहु महान् कार्यं कृतवती। ईश्वरस्य धन्यवादः यत् दूरवाणीतः केवलं ध्वनिम् आगच्छति, दुर्गन्धं न। इदानीं गच्छतु, भिक्षाम् आनयतु, तथा च भोजनं क्रयं करोतु। जी गुरु माता। तथा च नारायणी। जी गुरुमा। भवती लालचं मा करोतु तत्र। इदानीं गच्छतु, मया अपि शान्तिपूर्वकं कार्यं करणीयम् अस्ति। टके से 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 शान्ता भवन्तु सर्वे।
नमो नमः महोदय, नमो नमः। नमस्कारम। भवान् की विक्रयति? आम, पक्वटिका। पक्वटिका? भवान् तु शिक्षकः दृश्यते खलु, तथापि विक्रयं करोति पक्वटिका? अरे, अस्माकं राजा उक्तवान् यत् पक्वटिकां विक्रयमपि रोजगारमेव अस्ति। सम्यक्। चेत् किं भावं ददाति? टके सेर्। टके अर्थात्? भवान् तत् गीतं श्रुतवान् किम्? टाकी ओ टाकी ओ टाकी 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 रे। आम् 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 आम्। चेत् टाकी तस्य भ्राता टका अस्ति, तथा च टक्का अत्रत्य मुद्रा अस्ति। इदानीं सिर् किम् अस्ति इति तु जानाति न? आम्, सेर् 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 तत् न यत् सिधुपाजी बारंबार वदति। ओ गुरु ठोकताली। हे भगवान, अरे सेर अत्र भारं कर्तुम् इकाई अस्ति। इकाई? एक टक्या एक सेर पक्वटिका, एतत् तो बहु न्यूनमूल्यम् अस्ति। एक निमिष गोवर्धनी गोवर्धनी गोवर्धनी, अहम् एवं करोमि, सम्पूर्ण हट्टम् एकवारं भ्रमित्वा गच्छामि। भो देवी, भवत्या समीपे किम् अस्ति? चणकः चणकः। किं भावम्? टके सेर्। किम्? एतावत् अधिकं शुल्कं तत् पट्टवाटिका अस्ति मिलति, अत्र भवती चणकः अपि टके सेर् ददाति? आम्, अत्र सर्वं टके सेर् एव मिलति। न, सर्वं तो टके सेर् मेलुतिं न शक्नोति इति अहं सिद्धं कर्तुं शक्नोमि। स्वर्णिका, ए स्वर्णिका, स्वर्णिका जी। स्वर्णं किं भावं दीयते? टके सेर्। टके सेर् स्वर्णं? स्वर्णं टके सेर् चेत् मूल्यं तो एक टक्या एक क्विंटलं यावत् मिलितुं शक्नोति। न, लोहम् अपि एक टके सेर् इति भावेन एव मिलति। हे भगवान, इदानीं तु मम शिरोवेदना अस्ति। तर्हि औषधालयतः गुल्लिकां स्वीकरोति टके सेर्। शिरोवेदना गुल्लिका अपि टके सेर्? हे सखी, एतत् किं स्थलम् अस्ति? अहं वदामि, पूर्वं मम शाकं क्रयतु। शाकं? शाकं कि भावम्? टके सेर्। किं? शाकम् अपि टके सेर्? एतत् तु अद्भुतं स्थलम् अस्ति। अहं भवत्यै 1 टकां प्रेषितवान्। इदानीं वदतु, एतस्य देशस्य नाम किम् अस्ति? अंधेर नगरी। चेत् अस्य अंधेर नगर्याः राजा कः अस्ति? चौपट राजा। तथा च अस्माकं राज्यस्य एकः एव नियम यत् अंधेर नगरी चौपट राजा, टके सेर् भाजी टके सेर् खाजा। अहम् एवं करोमि, भवतां सर्वेषां कृते क्रयनिमित्तम् आदेशं दत्तवती। एकम् एकं कृत्वा सर्वान् वस्तूनि मम गुरोः गोवर्धनी गोवर्धनी चलतु सखी गोवर्धनी, आवां गुरोः समीपं गत्वा गुरुमपि एतत् शुभ समाचारं श्रावयावः।
प्रातः आरभ्य सायंकालम् अभवत् इदानीं पर्यन्तं नारायणी गोवर्धनी च न आगवत्यौ। चलतु अहं दूरवाणीं करोमि नारायणी गोवर्धनी। प्रणाम गुरुमा अद्य आवां सप्तटकां प्राप्तवत्यो। आवां सप्तटकैः सप्तसेर्वस्तूनि कृतवत्यो। अपि च त्रयसेर् भवतः पत्रसङ्केते अपि प्रेषितवत्यो। किं सप्तटकै सप्तसेराः? गोवर्धनी एतत् किं वदति? एकः निमिषः। आं गुरुजी सतत सत्य अस्ति। अस्मिन् नगरे सर्वस्य टकेसेरस्ति। टकेसेर शाकं, टकेसेर भाजी, टकेसेर खाजा, अरे टकेसेर पालकम् अस्ति, टकेसेर स्वर्णम और टकेसेर लोहम। अरे गुरुजी टकेसेर गुरु और टकेसेर शिष्य। टकेसेर गुरु टकेसेर शिष्यः। मां वदतु यत् तस्याः नगर्याः नाम तथा नगर्याः राजा नाम किम् अस्ति? अंधेर नगरी चौपट राजा। अंधेर नगरी चौपट राजा? अरे टकेसेर भाजी टकेसेर खाजा बालिके एतत् क्षणम् एव निर्गच्छतु ततः। किमर्थं गुरुजी? यत्र सर्वं समानं भवति तत्र अग्रिम भवितुम् इच्छा नष्टा भवति। अतएव प्रत्यागच्छतु। गुरुमा भवतं स्मरणं नास्ति किम्? बहुवारं वयं धनाभावात् कारणं व्रतं कृतवन्तः। तथा च एतादृशे स्थाने यत्र एकटकेन एकस्य जनस्य उदरपूर्तिः भवति तस्य कः त्यागं करिष्यति? गुरुमा अहं तु अत्रैव भविष्यामि। विनाश काले विपरीत बुद्धि चेत एक वचनं ददातु मम यत् कदापि समस्या भविष्यति चेत माम अवश्यं स्मरतु। गोवर्धनी बालिका भवती तो आगच्छति न? जी गुरुमा, उदरम् असम्यक् अस्ति, बुद्धि न गुरो ज्ञानम् अवश्यं स्वीकरिष्यामि और अहम् आगच्छामि। अस्तु बालुके नारायणी, पुनः मिलामः। अरे प्रभु, अस्माकं चौपट राजा अपि विचित्र अस्ति। लॉकडाउनस्य अवकाशे आनन्दं स्वीकृतं मालद्वीपम् आगतवान्। मम अपि तेन सह मिलितवान्, परन्तु सः एकाकी एव भ्रमति। अस्तु, इदानीम् ऑनलाइन राज्यसभाय आयोजनं करणीयं भविष्यति। महाराजस्य म्यूटम् अस्ति। अहम चौपट राजा अस्मि अस्मि, अहम चौपट राजा अस्मि अस्मि, अहम चौपट राजा अस्मि अस्मि, अहम चौपट राजा अस्मि अस्मि। अरे मूर्ख मंत्री, मूर्ख मंत्री! इदानीं पर्यन्तं राजसभायाः आरम्भं न कृतवान्। महाराज, भवान् कथं तर्जयति? भवान् मम पिता अस्ति वा? आम् आम्।
वदतु मालदीवः कथमस्ति? मालदीव मड आइलैंड ना मालदीव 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 अति सुन्दरः अस्ति। भवान् जानाति अत्र टाइगरः अपि आगतवान्, तर्हि अहं तेन सह अपि मिलितवान्। किमपि सम्भाषणं कृतवान्? आम् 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 अहं पृष्टवान् कथम् अस्ति। सः उक्तवान् कदाचितं भवान् वास्तविक टाइगरेण सह मिलितवान्। वास्तविक टाइगर। यदा सः मम पृष्ठे छिद्दितवान् तदा अहमपि ज्ञातवान् यत् सः वास्तविक टाइगर अस्ति। सः वास्तविक टाइगर श्राप न अस्ति। तदा अहं वास्तविक टाइगर श्रापेण सह मिलितवान्। टाइगर श्राप सः किम् उक्तवान्? स उक्तवान् अरे धावतु इतः। अस्तु इदानीं त्यजतु। अद्यतन प्रकरणं किमस्ति? आम् महाराज, अभियोगे प्रस्तुतं भवतु। त्राहिमं महाराज, त्राहिमं महाराज, अहं न्यायं ददातु। न्यायं महाराज, अहम् उक्तवान् यत् मम अजा कल्लुगणकस्य भित्तिपतत् कारणतः मृतवती। अहं न्यायं ददातु। अस्तु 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 अस्तु। भित्त्या अधः अजा महाराज मृतवती। तर्हि भित्ति ऑनलाइन आवाहयतु। महाराज, भित्ति ऑनलाइन न आगन्तुं शक्नोति। तर्हि न्यायं समाप्तम्। टाटा बाय बाय। महाराज, वदतु। महाराज, भित्ति ऑनलाइन न आगच्छति, परन्तु कल्लु वाणिज्य एतु आगन्तुं शक्नोति न। अस्तु कल्लु वणिकः। अरे कल्लु मन्या ऑनलाइन प्रस्तुतं भवतु। जयतु महाराज, जयतु महाराज, जयतु। कल्लु प्रिय बंधु वणिक, तव भीत्यः अधः अभियोग्यः अजा मृता। अतः भवान् अपि मृत्युं स्वीकरोतु। महाराज मम कोऽपि अपराधं नास्ति। महाराज मम कोऽपि अपराधं नास्ति। शिल्पी एव एतस्य भित्त्यानिर्माणं कृतवान्। अस्तु तर्हि शिल्पीं ऑनलाइन आवाहयतु। शिल्पी जयतु महाराज, जयतु महाराज, जयतु। अस्तु शिल्पिना शिल्पा। शिल्पी भो शिल्पी वदतु यत् एषा अजा कथं मृतवती? महाराज, मम किमपि अपराधं नास्ति। रामलालः चूनेवाला अस्ति न, सः मां न भवतम्
भवतमपि चूर्णां लाघयितवान् सः बहु असम्यक् चूर्णकस्य निर्माणं कृतवान् येन भित्तिः पतिता ओ रामलाल चूनावाला न सः निर्दोषमस्ति सः मम भार्यायाः पितृस्वस्त्रीपित्यः देवरः अस्ति रामलाल निर्दोषः अस्ति मंत्री वा निर्दोषः अस्ति 100% सत्यमस्ति महाराज। अतः एकं कार्यः कुर्मः। यः चूर्णे जलं स्थापितवान् तं वृष्टिः आवाहयामः। वृष्टिः प्रकटं भवतु। वृष्टि वृष्टि कुत्रमस्ति ए वृष्टि महाराज वृष्टि अस्ति वृष्टि भवान् चूर्णे अधिकं जलं स्थापितवान् एतस्मात् कारणात् वृष्टिः पतितवती तथा अजा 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 मृतवती। महाराज अहं सेवकः अस्मि मम किञ्चित् अपराधम् अपि नास्ति यदा अहं जलं विलयामि स्म तदा मम पुरतः कोत्वालस्य सवारिका आगच्छति स्म तस्मात् कारणात् जलम् अधिकं विलयम् अभवत्। अस्तु कोतवाल आगच्छति कोतवाल महोदय आगच्छतु। जयतु महाराज। जयं वयं कोऽपि नास्ति इदानीं अस्माकम् इतोपि न्यायं दातुं मनः नास्ति अतः अहं भवते रज्ज्याम् अवलम्बदण्डस्य आदेशं ददामि। परन्तु महाराज लॉकडाउन अस्ति अतः रज्जुः कः दास्यति? ओहो अस्तु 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 तर्हि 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 कोतवाल महाराज भवान् मूषकस्य विष्पानं करोतु मरोतु। परन्तु महाराज मम समीपे मूषकस्य विषं नास्ति मानवस्य विषयम् अस्ति। मम भार्या नियमित रूपेण मह्यं ददाति। तथापि न मृतवान् इदानीं पर्यन्तं निर्लज्ज। अरे इम्यूनिटी अस्ति महाराज इम्यूनिटी। अहं प्रतिदिने तस्मात् विषात् अधिकं विषैलं विषं पिबामि तत् अस्ति मम भार्यायाः हस्ताभ्यां निर्मितं भोजनम्। अस्तु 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 तर्हि तर्हि एतदृश्य मनुष्यस्य अन्वेषणं करोतु यस्य समीपे मूषकस्य विषमस्ति तथा च तस्मै दण्डं ददातु सभां विसर्जयतु। कोतवाल भवान् गच्छतु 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 गच्छतु। एतत् बहु सुलभम् अस्ति। अन्धेर नगर्याः जनाः अहम् आगच्छामि। गोवर्धनी पश्य पश्य गोवर्धनी अहं बादामेन क्रीडामि किन्तु भवती गुरुमातुः जाले पतित्वा रोटिं खादति तस्याः बुद्धिः भ्रष्टा जाता। अद्यतन शिक्षाणाम् ऐसा समस्या अस्ति ते अल्पज्ञानं किं प्रभवन्ति ते आगच्छन्ति यत् गुरु अपेक्षा अपि श्रेष्ठा अस्ति। हाँ एक निमिषः कश्चित् दूरभाषः कॉल आगच्छति। गोवर्धनी शृणु स्व कैमेरा माइक च पिधान कुरु अस्माकं वार्तां शृणु च। अस्तु अस्तु नमो नमः। सुप्रभात देवी अहं चन्द्रा वदामि। वयम् एकं योजनां प्रारम्भं कृतवन्तः। एत्या योजनया भवती 1 कोटि रूप्यकाणि प्राप्तुं शक्नोति।
₹1,00,00,000 का योजना अस्ति का? योजना एषा अस्ति देवी यत् यदि भवत्या समीपे मूषक मारितुं विषम् अस्ति तर्हि वयं भवते 1,00,00,000 दास्यामः। मूषकं मारितुं विषं तत् अस्ति अस्ति अत्र बहु मूषकाः अभवन् अतः या अहम् 1 सेरं कृतवती भवतु स्वीकरोतु वयम् 1,00,00,000 ददातु च। अरे नारायणी अहं चन्द्रा न अस्मि अहं चन्द्रकान्तः अस्मि अन्ध्रे नगर्याः आरक्षकः इदानीं भवान् 1,00,00,000 न प्राप्तवती अपि तु मृत्युं प्राप्तवती। मृत्युं मृत्युं किं किन्तु किमर्थम्? एतदर्थं यत् एकस्य नागरिकस्य अजा मृता जाता अहं मूषकं मारितुं विषं खादन्यस्य दण्ड प्राप्तवान् मम समीपे मूषकं मारितुं विषं नास्ति भवत्या समीपे अस्ति अतः भवती खादतु। भवतः दण्डं मम कृते एष नियमः कस्मिन् पुस्तके लिखितम् अस्ति? तस्मिन् पुस्तके यस्मिन् लिखितम् अस्ति यत् अन्धे नगर्याः सर्वाणि वस्तूनि टकेसेर् भावेन येन मिलन्ति भाजा अपि खाजा अपि च तत् नियमानुसारेण आरक्षकाः नागरिकाः च समानाः। न न यदि अहं विषं न खादिष्यामि तर्हि वयं भवत्याः माता पिता गुरु तव सखी गोवर्धनी च सर्वान् च वधं करिष्यामः। उद्यत 1 घण्टा उपरान्ते भवते दण्डं मिलिष्यति पुनः मिलामः। अरे गोवर्धनी मम भगिनी गोवर्धनी भवती श्रुतवती किं मम समीपे केवलं 1 घण्टा अस्ति। अरे गुरुम् आह्वयतु तथा च मम सहायता गुरुम्। अहं सम्पूर्णं वार्तालापं श्रुतवती दृष्टवती नारायणी दृष्टवती यत्र निःशुल्कं बादाम फलं खादितुं मिलति तत्रैव मूषकस्य विषं च खादनीयं भवति चेत् भवती मां मरितुम् अत्रैव त्यक्ष्यति गुरुमा। एवं कथं शिष्यः कीदृशम् अपि भवति किन्तु गुरु सर्वदा सद्गुरु भवति। कश्चित् उपायं करिष्यामि जी गुरुमा। तो अन्धे नगर्याः सर्वः जनाः ऑनलाइन सन्ति अद्य चौपट राजः न्यायमपि भविष्यति कर्तानं कुर्वन्तु। राजा जी अरे कर्तानं कुर्वन्तु। महाराज दुखी नारायणी रोदित्वा तस्या का दशा भविष्यति पश्यामः। नारायणी नमो नमः रक्षक महोदय। महाराज एषा तु प्रसन्न अस्ति। भगिनी भवत्यै पिता न विषं खादितुम् आज्ञा मिलिता अस्ति प्रसन्ना किमर्थमस्ति?
यतोहि मया विषं खादनीयमस्ति। हाँ? अरे मूर्खा अस्ति। अस्तु शीघ्रं खादितु मरितु। तिष्ठु महाराज तिष्ठु। मम समीपे अधिकं मूषकविषमस्ति, अतएव आं विषं खादितुं दण्डं देतां दण्डं। देवी भवती अपि मूर्खा अभवत् वा? तिष्ठतु एतत् पश्यति, मम समीपे द्रोणीपूरितं विषमस्ति, अतः दण्डं मां दीयताम्। एक निमिष अहम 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 चौपट राजा, अहम उलूकः अस्मि, अहम गर्दभः अस्मि, अहम मूर्खः अस्मि। मूर्ख। महाराज उत्तम उत्तम। महाराज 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 पुनः वदतु पुनः वदतु पुनः वदतु पुनः वदतु। अहम उलूकः अस्मि, अहम गर्दभः अस्मि, अहम मूर्खः अस्मि। किन्तु अहम एतावत् मूर्खः अपि नास्ति। हे बुधिया वदतु, भवन्तः मरितुम् एतावत् उत्सुकाः किमर्थं सन्ति? महाराज महाराज, वस्तुतः एषा वार्ता अस्ति यत् ज्योतिषस्य आकलनेन इदानीं बहु सम्यक् योगः अस्ति। इदानीं यः मूषकस्य विषं खादित्वा मरिष्यति सः स्वर्गं प्राप्स्यति। अपि च यदि पुरुषः मरिष्यति चेत तस्मै 270 मणि मेलिष्यति। हाँ? सत्यं सत्यं? आम् पश्यतु वाट्सएप मध्ये लिखितम् अस्ति। यदि व्हाट्सएप मध्ये लिखितम् अस्ति तर्हि सत्यम् एव अस्ति, सत्यम् एव अस्ति। तर्हि अहं विषं खादिष्यामि। न विषम् अहं खादिष्यामि गुरुमां। अहं खादिष्यामि गुरुमां। अहं खादिष्यामि। अरे शान्तं भवन्तु, शान्तं भवन्तु। किमर्थं खादिष्यति? भवन्तः किमर्थं खादिष्यन्ति? एषा राजाज्ञा मम अस्ति। प्रत्येकस्य कार्यस्य उत्तरदायित्वं मम अस्ति। अतः विषमपि अहम् एव खादिष्यामि। सैनिक मम सैंडविच ब्रेड सैंडविच मध्ये लावण्यका स्थाने विषम स्थापयित्वा आनयतु। धन्यवाद धन्यवाद धन्यवाद। विषयुक्त सैंडविच, विषयुक्त ब्रेड सैंडविच। अस्तु इदानीं अहं स्वर्गं गमिष्यामि। 270 मणया सह मेलयिष्यामि। तथा च स्वर्गम् अपि अन्धेरनगरी रूपेण निर्माणं करिष्यामि। चौपट राजा अहं चौपट राजा अस्मि अस्मि। अहं गमिष्यामि मणयः, अहम् आगच्छामि। आयुष्मान हो चौपट राजा, आयुष्मान। अरे आयुष्मान किमर्थम् अंत मरामि न? अहं चौपट राजा अस्मि अस्मि। अहं चौपट राजा, अहं मरामि, अहं मरामि, अहं मरामि। तालियां, नाटक खत्म। बहुत बहुत धन्यवाद।
हम संस्कृत भारती के आभारी है कि उन्होंने हमें ये मौका दिया ये नाटक करने के लिए। मैं आपको कैरेक्टर से मिलाया था। गुरुदेव की भूमिका में थे, गुरु माँ की भूमिका में थी अनुपमा भिंडर। नमो नमः। नमो नमः। नारायणी की भूमिका में थी कुसुम जैन जी। गोवर्धनी की भूमिका कर रही हैं प्रतिभा दुबे। नमो नमः। नमो नमः। पकोड़े वाला पकोड़े वाले की भूमिका में है श्री शशिकांत साइबे। उन्होंने कल्लू बनिए का अभिनय भी किया था। कल्लू बनिए का रोल भी इन्होंने किया था। चने वाली रोल में है श्री लक्ष्मी पेंडिकोंडला। नमो नमः। नमो नमः। ज्वेलर का रोल किया था नीलू जैन जी ने। इन्होंने बाद में फरियादी का रोल भी किया था। सब्जी वाला बने अर्णव दुबे। नमो नमः। मंत्री के रोल में है वरण्य उपाध्याय। और हाँ, और कोतवाल के रोल में हिमाद्री जोशी। नमो नमः। जिन्होंने इस नाटक का आधुनिकीकरण भी किया है। और चौपट राजा के अभिनय कर रहे हैं ऋषि उपाध्याय जी। बहुत बहुत धन्यवाद आप सबका। और इस नाटक का संस्कृत में अनुवाद किया है श्री चेतन गोयल जी ने। बहुत बहुत धन्यवाद। ओवर टू चेतन जी। धन्यवाद। धन्यवाद महोदय, धन्यवाद। इदानीम् अहं नृत्यस्य कृते अंजड़ बड़वनी मध्यप्रदेशतः गायत्री शर्मा भगिनीं निवेदयामि यत् सा एक सुन्दरं नृत्यं प्रस्तुतं कुर्यात्। गायत्री भगिनी।